भारतीयदर्शनस्य मूलग्रन्थमस्ति न्यायसूत्र। भारतीयदर्शनस्य चिन्तनपरम्परायाः प्राचीनतमं दर्शनम् अस्ति साङ्ख्यदर्शनम्। साङ्ख्यकारिका कस्य दर्शनस्य आधारस्ति? साङ्ख्यदर्शनस्य। योगदर्शनस्य प्रवर्तक अस्ति पतञ्जलि। योगसूत्र कति पादेषु विभक्तः अस्ति? 4। पतञ्जलि अनुसारं चित्तवृत्तीनां निरोधः किम् उच्यते? योग। वैशेषिक दर्शनस्य प्रवर्तक अस्ति कणाद। वैशेषिक साहित्यस्योपरि आधारितं कणादस्य प्रमुखग्रन्थमस्ति वैशेषिक सूत्र। पुरुष प्रकृति नामकं तत्त्वद्वयमेव नित्यतत्त्वरूपेण कुत्र स्वीक्रियते? सांख्यदर्शने। सांख्यदर्शने कति प्रमाणानि स्वीकृतानि? 3। सांख्यै प्रतिपुरुषं भिन्नः पुरुषः किं स्वीक्रियते? जीवात्मेति। प्रकृति कति गुणात्मिका? त्रिगुणात्मका। त्रिगुणात्मिका। सत्वं कीदृशं भवति? सुखात्मक। प्रकृतिपुरुषयोः संयोगात् किं जायते? सृष्टि जायते। विपर्याय शक्ति तुष्टि सिद्धि भेदेन कति विध भवति? चतुर्विध। प्रसर्वधर्मा कति गुणात्मिका प्रकृति स्वभावदेव पुरुषस्य भोगान् सम्पादयति? त्रिगुणात्मिका। प्रकृति नित्य परिणामित्वात् किं न संभवति? मोक्षः। वेदांत शास्त्र अनुसारं ब्रह्म एव कीदृशम्? सत्यम्। अनुबन्धानि कति विधानि भवति? चतुर्विधानि। नित्य शुद्ध बुद्ध ब्रह्म तत्त्वे नानारूपात्मकस्य अनित्यस्य जगतः आरोपो किम् उच्यते? अध्यारोप। यथार्थरूपेण अवस्थिते वस्तुनि मिथ्या प्रतीतिरूपाण्यभावो कतिधा भवति? द्विधा। सूक्ष्मशरीरेषु कति अवयवा भवन्ति? 17 पंच ज्ञानेन्द्रियाणि आकाशस्यात् गुणात् उद्भवति सत्त्वगुणम्। निश्चयात्मिका अन्तःकरणवृत्तयः सन्ति। बुद्धि। अनुसन्धानात्मिकान्तःकरणवृत्तिः केन सम्बन्धः? चित्तेन। ऊर्ध्वगमनशीलः नासाग्रस्थायी च का भवति? वायुः। एतत् कोशद्वयम् एव सम्मिलितरूपेण किम् उच्यते? सूक्ष्मशरीरम्। पञ्चीकरणेन वायुः अन्तर्गते उपलब्धम् अस्ति। शब्द स्पर्शः। प्रत्येक महाभूतस्य एक अर्धभाग चत्वारश्च कति भागा कृताः? अष्टमांशभागा। रज्जौ सर्पः इति आरोपः अस्ति। अध्यारोप। वेदान्तदर्शनस्य कति प्रस्थाना मन्यते? 3। साक्षात् ब्रह्म प्रतिपादक वाक्यं कथ्यते? महावाक्यम्।
गुरूपदेशेन स्वात्मनः भावेन च जीव ब्रह्मैक्यं प्राप आत्मगतम् अज्ञानं यदा विनश्यति तदेव भवति अखंड ब्रह्म साक्षात्कारो। तर्कसङ्ग्रहस्य रचनाकारो अस्ति अन्नमभट्टः। तर्कसङ्ग्रहग्रन्थ केन दर्शनेन सम्बन्धो अस्ति वैशेषिक। अन्नमभट्टानुसारेण पदार्थाः सन्ति सप्त पदार्थाः। नित्यम् एकम् अनेकानुगतं किं मन्यते सामान्यम्। कारणस्य तृतीया विशेषता अस्ति आनुपाधिकता। न्यायस्य कार्यकारणसिद्धिसिद्धान्तं किं कथ्यते असत्कार्यवाद। इन्द्रियार्थसन्निकर्षजन्यज्ञानं कीदृशं प्रत्यक्षम्। सन्निकर्षस्य कति भेदा मन्यते षड्भेदा। प्रत्यक्षाधारितं ज्ञानं किं कथ्यते अनुमानम्। गोसदृशः गवयः इति कस्य उदाहरणम् अस्ति उपमानस्य। आप्तवाक्यं किं मन्यते शब्दः। पदसमूहात्मक वाक्येषु भवति अर्थबोधः। स्वतः प्रमाण एवं प्रतः प्रमाणस्य चर्चा कुत्र प्राप्यते तर्कसङ्ग्रहे। तर्कभाषाया प्रतिपाद्यं प्रमुखतः प्रमाण प्रमेयादि गौतम सूत्रोक्तानां कतिपदार्थानां निरूपणम् अस्ति षोडश पदार्थानाम्। आत्मा आदि प्रमेयाणां तत्त्वज्ञानात् भवति मोक्षः। केशवमिश्र अनुसारेण पदार्थस्य कति प्रकाराः सन्ति षड्। सामान्य असमवायि कर्म स्वरूपं च किं कथ्यते गुणम्। प्रमाकरणं किं कथ्यते प्रमाणम्।